द्वादश स्कन्धः अथाष्टमोऽध्यायः 8th chapter from sloka 1. शौनक उवाच शौनक उवाच शौनक उवाच सूतजीव चिरं साधो वदनो वदतां वर सूदजीव चिरं साधो वदनो वदनां तवर सूदजीव चिरं साधो वदनो वदतां वर तमस्य पारे भ्रमतां ऋणां त्वं पारदर्शनः तमस्य पारे भ्रमतां नृणां त्वं पारदर्शनः तमस्य पारे भ्रमतां नृणां त्वं पारदर्शनः शौनक उवाच सुभजीव चिरं साधो वदनो वदतां वर तमस्य पारे भ्रमतां नृणां त्वं पारदर्शनः आहुश्चिरायुषं ऋषिं मृकण्डतनयं जनाः यः कल्पान्ते उर्वरितः येन ग्रस्तमिदं जगत् स वा अस्मत्कुलोत्पन्नः कल्पेऽस्मिन् भार्गवर्षभः सवास्मत्कुलोत्पन्नः कल्पेऽस्मिन् भार्गवर्षभः सवास्मत्कुलोत्पन्नः कल्पेऽस्मिन् भार्गवर्षभः नैवाधुनापि भूतानां सम्प्लवः कोऽपि जायते नैवायुधापि भूतानां सम्प्लवः कोऽपि जायते नैवायुधापि भूतानां नैवाधुनापि नैवाधुनापि भूतानां सम्प्लवः कोऽपि जायते नैवाधुनापि भूतानां सम्प्लवः कोऽपि जायते सवास्मत्कुलोत्पन्नः कल्पेऽस्मिन् भार्गवर्षभः नैवाधुनापि भूतानां सम्प्लवः कोऽपि जायते एक एवार्णवे भ्राम्यन् ददर्श पुरुषं किल पटपत्रपुटे तोकं शयानं त्वेकमद्भुतम् एष नः संशयो भूयात् सूतकौतूहलं यतः एष नः संशयो भूयान् सूदकौतूहलं यतः एष नः संशयो भूयान् सूदकौतूहलं यतः तं नश्चिन्धि महायोगिन् पुराणेष्वपि सम्मतः तं नश्चिन्ति महायोगिन् पुराणेष्वपि सम्मतः तं नश्चिन्ति महायोगिन् पुराणेष्वपि सम्मतः एष नः संशयो भूयान् सूदकौतूहलं यतः तं नश्चिन्ति महायोगिन्
पुराणेष्वपि सम्मदः सूत उवाच सूत उवाच सूत उवाच पृष्टस्त्वया महर्षेयम् कृतो लोकभ्रमापहः प्रस्त्रया महर्षेयम् कृतो लोकभ्रमापहः प्रस्त्रया महर्षेयम् कृतो लोकभ्रमापहः नारायण कथा यत्र गीता कलिमलापः नारायण कथा यत्र गीता कलिमलापः नारायण कथा यत्र गीता कलिमलापः सूत उवाच प्रश्नस्त्वया महर्षेयम् कृतो लोकभ्रमापः नारायण कथा यत्र गीता कलिमलापः प्राप्तद्विजाति संस्कारः मार्कण्डेयः पितुक्रमात् प्राप्तद्विजाति संस्कारः मार्कण्डेयः पितुक्रमादे प्राप्तद्विजाति संस्कारः मार्कण्डेयः पितुक्रमादे छन्दांस्यधीत्य धर्मेण तपस्वाध्याय संयुतः छन्दांस्यधीत्य धर्मेण तपस्वाध्याय संयुतः छन्दांस्यधीत्य धर्मेण तपस्वाध्याय संयुतः प्राप्तद्विजाति संस्कारः मार्कण्डेयः पितुक्रमादे छन्दांस्यधीत्य धर्मेण तपस्वाध्याय संयुतः बृहद्ब्रदरः शान्तः जटिलो वल्कलाम्बरः वरदधरश्रान्तः जटिलो वल्कलाम्बरः बृहद्ब्रदधरश्रान्तः जटिलो वल्कलाम्बरः बिभ्रत्कमण्डलुं दण्डम् उपवीतं समेखलम् बिभ्रत्कमण्डलम् दण्डम् उपवीतं समेखलम् बिभ्रत्कमण्डलम् दण्डम् उपवीतं समेखलम् बृहद्ब्रदधरश्रान्तः जटिलो वल्कलाम्बरः बिभ्रत्कमण्डलम् दण्डम् उपवीतं समेखलम् कृष्णाजिनं साक्षसूत्रम् कुशांश्च नियमर्धये कृष्णाजिनं साक्षसूत्रं कुशालं च नियमर्दये कुशांश्च कुशां च नियमर्दये कृष्णाजिनं साक्षसूत्रं कुशां च नियमर्दये अज्ञर्कगुरुविप्रात्मा स्वच्छयन् सन्ध्ययोर्हरि विप्रात्मः वर्चयन् सन्त्ययोर्हरिम् अप्यर्कगुरुविप्रास्मन् वर्चयन् अज्ञर्कगुरुविप्रात्मा अर्क्य अर्क्यर्क अग्न्यर्कगुरुविप्रात्मा अग्नियर्कगुरुविप्रात्म वर्चयन् सन्त्ययोर्हरिम् अग्न्यर्कगुरुविप्रात्मन् अर्चयन् सन्त्ययोर्हरिम् कृष्णाजिनं साक्षसूत्रं कुशां च नियमर्तये अग्न्यर्कगुरुविप्रात्मन् वर्चयन् सन्त्ययोर्हरिम् अग्नि अर्कगुरुविप्रात्मा स्व अर्चयन् सन्ध्ययोर्हरि இன்னொரு வாட்டி சொல்லுங்க अग्नि अर्कगुरुविप्रात्मा स्वार्चयन् सन्ध्ययोर्हरि ஸ்வர்ச்சயன ஸ்வார்ச்சயன स्व अर्चयन् हम्म. स्व अर्चयन्
अज्ञर्क गुरु विप्रात्म स्वर्चयन् सन्त्ययोर्हरिम् अज्ञर्क गुरु विप्रात्म स्वर्चयन् सन्त्ययोर्हरिम् सायं प्रातः स गुरुवे भैक्ष्यमाहृत्य वाग्यतः उभुजे गुर्वनुज्ञातः सकृन्नो चेदुपोषितः एवं तपस्वाध्यायपरो वर्षाणामयुतायुतम् एवं तपस्वाध्यायपरो वर्षाणाम् अयुतायुतम् एवं तपस्वाध्यायपरो वर्षाणाम् अयुतायुतम् आराधयन् हृषीकेशम् जिज्ञे मृत्युं सुदुर्जयम् आराधयन् ऋषिकेशम् जिज्ञे मृत्युम् सुदुर्जयम् आराधयन् ऋषिकेशम् जिज्ञे मृत्युम् सुदुर्जयम् एवं तपस्वाध्यायपरो वर्षाणामयुतायुतम् आराधयन् ऋषिकेशम् जिज्ञे मृत्युम् सुदुर्जयम् ब्रह्मा भृगुर्बभो दक्षः ब्रह्मपुत्राश्च ये परे त्रिदेव पितृभूतानि तेनासन्नति विस्मिताः इत्थं बृहद्व्रतधरः तपस्वाध्याय संयमैः इत्थं बृहत्प्रदरस्पतपः इत्थं बृहद्व्रतधरः तपस्वाध्याय संयमैः इत्थं बृहत्वृदतरः तपस्वाध्याय संयमैः इत्थं बृहत्वृदतरः तपस्वाध्याय संयमैः दद्यावधोक्षजं योगे ध्वस्तक्लेशान्तरात्मना दत्यावदोक्षजं योगी त्वस्तक्लेशान्तरात्मना दत्यावदोक्षजं योगी त्वस्तक्लेशान्तरात्मना इत्थं बृहत्वृदधरः तपस्वाध्याय संयमैः दत्तावदोक्षजं योगी त्वस्तक्लेशान्तरात्मना तस्यैवं युञ्जतश्चित्तम् महायोगेन योगिनः यतीयाय महान् कालः मन्वन्तरषडात्मकः यतीयाय महान् कालः मन्वन्तरषडात्मकः
यदीयाय महान् कालः मन्वन्तरषडात्मकः तस्यैवं युञ्जतश्चित्तं महायोगेन योगिनः यदीयाय महान् कालः मन्वन्तरषडात्मकः एतत्पुरन्दरो ज्ञात्वा सप्तमेऽस्मिन् किलान्तरे एतत्पुरन्तरो ज्ञात्वा सप्तमेऽस्मिन् किलान्तरे एतत्पुरन्तरो ज्ञात्वा सप्तमेऽस्मिन् किलान्तरे तपो विशङ्कितो ब्रह्मन् आरेभे तद्विघातनम् तपो विशङ्कितो ब्रह्मन् आरेवे तद्विघातनम् तपो विशङ्कितो ब्रह्मन् आरेवे तद्विघातनम् एतत्पुरन्तरो ज्ञात्वा सप्तमेऽस्मिन् किलान्तरे तपो विशङ्कितो ब्रह्मन् आरेवे तद्विघातनम् गन्धर्वाप्सरसः कामम् वसन्तमलयानिलौ मुनये प्रेषयामास रजस्तोकमदौ तथा मुनये प्रेषयामास रजस्तोकमदौ तथा मुनये प्रेषयामास रजस्तोकमदौ तथा गन्धर्वाप्सरसकामम् वसन्तमलयानिलो मुनये प्रेषयामास रजस्तोकमदौ तथा ते वैतदाश्रमं जग्मुः हिमाद्रेः पार्श्वम् उत्तरे देवैतदाश्रमं जग्मुर् इमाद्रे पार्श्वम् उत्तरे देवैतदाश्रमं जग्मुर् इमाद्रे पार्श्वम् उत्तरे ते वैतदाश्रमं जग्मुः हिमाद्रे पार्श्व उत्तरे देवैतदाश्रमं जग्मुः इमाद्रे पार्श्व उत्तरे देवैतदाश्रमं जग्मुः इमाद्रे पार्श्व उत्तरे पुष्पभद्रा नदी अत्र चित्राख्या च शिला विभो पुष्पभद्रा नदी यत्र चित्राख्या च शिला विभो पुष्पभद्रा नदी यत्र चित्राख्या च शिला विभो देवैतदाश्रमं जग्मुर् इमाद्रे पार्श्व उत्तरे पुष्पभद्रा नदी यत्र चित्राख्या च शिला विभो तदाश्रमपदं पुण्यं पुण्यद्रुमलजालकाञ्चितम् पुण्यद्विजकुलाकीर्णं पुण्यामलजलाशयम् मत्तभ्रमरसङ्गीतं मत्तकोकिलकूजितम् मत्तभ्रमरसङ्गीतं मत्तकोकिलकूजितं मत्तभ्रमरसङ्गीतं मत्तकोकिलकूजितम् मत्तबर्हि नटाटोपं मत्तद्विजकुलाकुलम्
मत्तभर्गिनटाटोपम् मत्तद्विजकुलाकुलम् मत्तभर्गिनटाटोपम् मत्तद्विजकुलाकुलम् मत्तभ्रमरसङ्गीतम् मत्तकोकिलकूजिदम् मत्तभर्गिनटाटोपम् मत्तद्विजकुलाकुलम् वायुः प्रविष्ट आदाय हिमनिर्झरशीकरान् वायुप्रविष्ट आदाय हिमनिर्झरशीकरान् वायुप्रविष्ट आदाय हिमनिर्झरशीकरान् सुमनोभिः परिष्वक्तः ववौ उत्तम्भयन् स्वरम् सुमनोभिपरिष्वक्तः भवदुत्तमभयं स्मरन् सुमनोभिपरिष्वक्तः भवदुत्तमभयं स्मरन् वायुः प्रविष्ट आदाय हिमनिर्झरशीकरान् सुमनोभिपरिष्वक्तः भवदुत्तमभयं स्मरन् उद्यच्चन्द्रविशावक्त्रः प्रवालस्तव कालिभिः उद्यच्चन्द्रनिशावक्त्रः प्रवालस्तबकालिभिः उद्यच्चन्द्रनिशावक्त्रः प्रवालस्तबकालिभिः गोपद्रुमलताजालेः तत्रासीत् कुसुमाकरः गोपद्रुमलताजालैः तत्रासीत् कुसुमाकरः गोपद्रुमलताजालैः तत्रासीत् कुसुमाकरः उद्यच्चन्द्रनिशावक्तः प्रबालस्तबकालिभिः गोपद्रुमलताजालैः तत्रासीत् कुसुमाकरः अन्वीयमानो गन्धर्वैः गीतवादित्रयूथकैः अदृश्यदात चापेषु स्वस्त्रीयूतपतिस्मरः श्री हरये नमः नमः स्मरणं